श्री आञ्जनेय स्तोत्रम्। महेश्वर उवाच। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वभयापहं सर्वकामप्रदं नृणां हनुमत् स्तोत्रमुत्तमम्। तप्तकाञ्चन सङ्कासं नानारत्नविभूषितम् उद्दालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपिन संयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रियात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमामस्तं जपाकुसुमसन्निभं नानाभूषणसंयुक्तं आञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्य राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरस्थितं देवं नमामि कपिनायकं तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्द्यं लङ्काप्रसादभञ्जनम् अतसि पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अङ्कुशं च दधानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाकुशाभयकरं धृट्टङ्कं नमाम्यहं सुरासुरगणः सर्वः संस्तुतं प्रणमाम्यहम्। एवं ध्याये नरो नित्यं सर्वपापैः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वभयापहं सर्वकामप्रदं नृणां हनुमत् स्तोत्रमुत्तमम्। तप्तकाञ्चन सङ्कासं नानारत्नविभूषितम् उद्दालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपिन संयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रियात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमामस्तं जपाकुसुमसन्निभं नानाभूषणसंयुक्तं आञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्य राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरस्थितं देवं नमामि कपिनायकं तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्द्यं लङ्काप्रसादभञ्जनम् अतसि पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अङ्कुशं च दधानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाकुशाभयकरं धृट्टङ्कं नमाम्यहं सुरासुरगणः सर्वः संस्तुतं प्रणमाम्यहम्। एवं ध्याये नरो नित्यं। सर्वपापैः प्रमुच्यते। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वभयापहं सर्वकामप्रदं नृणां हनुमत् स्तोत्रमुत्तमम्। तप्तकाञ्चन सङ्कासं नानारत्नविभूषितम् उद्दालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपिन संयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रियात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमामस्तं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्य राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरस्थितं देवं नमामि कपिनायकं तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्द्यं लङ्काप्रसादभञ्जनम् अतसि पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अङ्कुशं च दधानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाकुशाभयकरं धृटङ्कं नमाम्यहं सुरासुरगणः सर्वः संस्तुतं प्रणमाम्यहम्। एवं ध्याये नरो नित्यं सर्वपापैः प्रमुच्यते। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वभयापहं सर्वकामप्रदं नृणां हनुमत् स्तोत्रमुत्तमम्। तप्तकाञ्चन सङ्कासं नानारत्नविभूषितम् उद्दालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपिन संयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रियात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमामस्तं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्य राक्षसान्तं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरस्थितं देवं नमामि कपिनायकं तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्द्यं लङ्काप्रसादभञ्जनम् अतसि पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अङ्कुशं च दधानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाकुशाभयकरं धृटङ्कं नमाम्यहं सुरासुरगणः सर्वः संस्तुतं प्रणमाम्यहम्। एवं ध्याये नरो नित्यं सर्वपापैः प्रमुच्यते। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वभयापहं सर्वकामप्रदं नृणां हनुमत् स्तोत्रमुत्तमम्। तप्तकाञ्चनसङ्कासं नानारत्नविभूषितम् उद्दालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपिनसंयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रियात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमामस्तं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं। पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्य राक्षसान्तं नमाम्यहम्। अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरस्थितं देवं नमामि कपिनायकं। तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम्। अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्द्यं लङ्काप्रसादभञ्जनम्। अतसि पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं। द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अङ्कुशं च दधानं च कपिवीरं नमाम्यहं। त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं। मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाकुशाभयकरं धृटङ्कं नमाम्यहं। सुरासुरगणः सर्वः संस्तुतं प्रणमाम्यहम्। एवं ध्याये नरो नित्यं सर्वपापैः प्रमुच्यते। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वभयापहं सर्वकामप्रदं नृणां हनुमत् स्तोत्रमुत्तमम्। तप्तकाञ्चनसङ्कासं नानारत्नविभूषितम् उद्दालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपिनसंयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रियात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमामस्तं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं। पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्य राक्षसान्तं नमाम्यहम्। अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरस्थितं देवं नमामि कपिनायकं। तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम्। अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्द्यं लङ्काप्रसादभञ्जनम्। अतसि पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं। द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अङ्कुशं च दधानं च कपिवीरं नमाम्यहं। त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं। मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाकुशाभयकरं धृटङ्कं नमाम्यहं। सुरासुरगणः सर्वः। संस्तुतं प्रणमाम्यहम्। एवं ध्याये नरो नित्यं सर्वपापैः प्रमुच्यते। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वभयापहं सर्वकामप्रदं नृणां हनुमत् स्तोत्रमुत्तमम्। तप्तकाञ्चन सङ्कासं नानारत्नविभूषितम् उद्दालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपिन संयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रियात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमामस्तं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं। पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्य राक्षसान्तं नमाम्यहम्। अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरस्थितं देवं नमामि कपिनायकं। तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम्। अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्द्यं लङ्काप्रसादभञ्जनम्। अतसि पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं। द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अङ्कुशं च दधानं च कपिवीरं नमाम्यहं। त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं। मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाकुशाभयकरं धृट्टङ्कं नमाम्यहं। सुरासुरगणः सर्वः संस्तुतं प्रणमाम्यहम्। एवं ध्याये नरो नित्यं सर्वपापैः प्रमुच्यते। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वभयापहं सर्वकामप्रदं नृणां हनुमत् स्तोत्रमुत्तमम्। तप्तकाञ्चन सङ्कासं नानारत्नविभूषितम् उद्दालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपिन संयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रियात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमामस्तं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं। पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्य राक्षसान्तं नमाम्यहम्। अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरस्थितं देवं नमामि कपिनायकं। तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम्। अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्द्यं लङ्काप्रसादभञ्जनम्। अतसि पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं। द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अङ्कुशं च दधानं च कपिवीरं नमाम्यहं। त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं। मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाकुशाभयकरं धृट्टङ्कं नमाम्यहम्। सुरासुरगण है सर्व है संस्तुतं प्रणमाम्यहम्। एवं ध्याये नरो नित्यं सर्व पापैः प्रमुच्यते। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वभयापहं सर्वकामप्रदं नृणां हनुमत् स्तोत्रमुत्तमम्। तप्त काञ्चन सङ्कासं नानारत्नविभूषितम् उद्दालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपिन संयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रियात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमामस्तं जपाकुसुमसन्निभं नानाभूषणसंयुक्तं आञ्जनेयं नमाम्यहं। पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्य राक्षसान्तं नमाम्यहम्। अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरस्थितं देवं नमामि कपिनायकं। तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम्। अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्द्यं लङ्काप्रसादभञ्जनम्। अतसि पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं। द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अङ्कुशं च दधानं च कपिवीरं नमाम्यहं। त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं। मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाकुशाभयकरं धृट्टङ्कं नमाम्यहम्। सुरासुरगणः सर्वः संस्तुतं प्रणमाम्यहम्। एवं ध्याये नरो नित्यं सर्वपापैः प्रमुच्यते। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वभयापहं सर्वकामप्रदं नृणां हनुमत् स्तोत्रमुत्तमम्। तप्त काञ्चन सङ्कासं नानारत्नविभूषितम् उद्दालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपिन संयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रियात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमामस्तं जपाकुसुमसन्निभं नानाभूषणसंयुक्तं आञ्जनेयं नमाम्यहम्। पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्य राक्षसान्तं नमाम्यहम्। अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरस्थितं देवं नमामि कपिनायकं। तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम्। अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्द्यं लङ्काप्रसादभञ्जनम्। अतसि पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं। द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अङ्कुशं च दधानं च कपिवीरं नमाम्यहं। त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं। मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाकुशाभयकरं धृट्टङ्कं नमाम्यहम्। सुरासुरगणः सर्वः संस्तुतं प्रणमाम्यहम्। एवं ध्याये नरो नित्यं सर्वपापः प्रमुच्यते। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वभयापहं सर्वकामप्रदं नृणां हनुमत् स्तोत्रमुत्तमम्। तप्तकाञ्चन सङ्कासं नानारत्नविभूषितम् उद्दालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपिन संयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तबालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रियात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं। त्रिमूर्त्यात्मकमामस्तं जपाकुसुमसन्निभं नानाभूषणसंयुक्तं आञ्जनेयं नमाम्यहम्। पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्य राक्षसान्तं नमाम्यहम्। अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरस्थितं देवं नमामि कपिनायकं। तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम्। अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्द्यं लङ्काप्रसादभञ्जनम्। अतसि पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं। द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अङ्कुशं च दधानं च कपिवीरं नमाम्यहम्। त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं। मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाकुशाभयकरं धृट्टङ्कं नमाम्यहम्। सुरासुरगणः सर्वः संस्तुतं प्रणमाम्यहम्। एवं ध्याये नरो नित्यं सर्वपापः प्रमुच्यते। प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। इति श्री आञ्जनेय स्तोत्रं सम्पूर्णम्।